ॐ श्री साई राम। आद्यनादिरजोऽनन्तो व्यक्तो व्यक्तक्रमोक्रमः अग्रगण्योर्धनारीशः सर्वपुण्यफलप्रदः। साई साईश्वरः साई रामः साई गणाधिपः साई कृष्णः सदानन्दः साई माता सताङ्गतिः। सद्गुरुर्भगवान् बाबा सायाकारोऽखिलेश्वरः परिपूर्णोऽखिलाधारः सच्चिदानन्दविग्रहः। ब्रह्माण्डनायकोच्चिन्त्यः सङ्ख्यातीतगुणात्मकः समर्थश्चञ्चलोऽतीतः कुबेरो दिव्यसुन्दरः। अतिलावण्यरूपात्मातिसुन्दरमुखाम्बुजः अत्युत्थार्यतुलो दृश्योद्भुतकृतमरप्रभुः। अनन्तकल्याणगुणो नामयोद्भुतविग्रहः अनाथवत्सलो नाथनाथ प्रेमप्रदायकः। अनन्तसौख्यदो नाथ रक्षको पूर्वशक्तिमान् अनघोनादिनिधनो निवृत्तात्मा पराजितः। अज्ञाननाशकोऽन्तर्याम्यनन्तनुतकीर्तनः अनुग्रहकृदमरोऽनेकमूर्तिरभीष्टदः। आश्चर्यशक्तिराचार्यः शुद्धान्तः करणप्रदः अपमृत्युविनाश्येको भेदानन्दप्रदायकः। अप्रमेयोपारशक्तिरपवर्गप्रदायकः अपान्तरात्मा भयदो भयहस्तोऽरुणाचलः। अमराधीश्वरो मर्त्यो व्ययो मितपराक्रमः अमोघसम्पदक्षोभ्यो क्षयो वीतनिजगृहः। अमृतवर्ष्यं मृतवागभिलाषाप्रपूरकः अशक्यरहित आपद्बान्धवोऽन्तकनिग्रहः। अष्टसिद्धिप्रदकेशमण्डिताङ्गो भयापहः असहायसहायोऽहङ्कारनाशीभिषग्वरः। आदिशेषस्वप्रकाश आर्तत्राणपरायणः आर्तसंरक्षणदृष्टिः सर्वागमसुसंस्कृतः। आत्मानन्दो गुणातीत आत्मतत्त्वप्रबोधकः आत्मस्वरूपको गङ्गाधर आदर्शपूरुषः। आत्मा रामः कामरूप आत्मानात्मप्रबोधकः आदिशक्तिः कलाधार आदिदेवः कृपाकरः। आदिवस्तुः कामनाशः कर्मध्वंस्यादिपूरुषः आदिकूर्मः कालकाल आद्यन्तरहितो गुहः। आधारशक्तिरानन्द आधारनिलयो गुरुः आधिव्याधिहरः कामक्रोधध्वंस्यूर्ध्वपालकः। आनन्ददः कल्पभूज आनन्दभरितो जयी आपन्निवारकः कालकण्ठ आरोग्यदायकः। आपस्तम्भसुसूत्रोद्भूराशापाशविनाशकः आश्चर्यरूप आह्लादवदनः कामितार्थदः। आञ्जनेयकृतज्ञानो वश आश्रितरक्षकः श्रुतीतिहाससंस्तुत्य इन्द्रभोगफलप्रदः। इन्द्रादिप्रियः करुणानिधिराश्रितवत्सलः इच्छाशक्तिक्रियाशक्तिज्ञानशक्तिस्वरूपकः। ईतिभीतिहरः काल इष्टकाम्यफलप्रदः ईश्वराम्बासुतख्यातिप्रदः केचरसंस्तुतः। सर्पभूषणभूषाढ्यो सर्वखेचरसुप्रियः उदारकीर्तिरुत्साह येषणात्रयवर्जितः। उपद्रवहरः क्रोधनास्यूर्जितशासनः ऋजुरूपो ऋजुकरः ऋजुमार्गप्रदर्शकः। ऋणत्रयविनाशिष्टो ऋषिदेवगणस्तुतः ऊदीप्रसादसन्दाता उमेश्वरस्वरूपकः। ऐश्वर्यदायको गानप्रियप्रेमस्वरूपकः ईकाररूप उत्कृष्टो निवृत्तोपाधिरीश्वरः। ओङ्कारप्रिय उन्मत्तः ओङ्कारपरमार्थकः औदार्यशील ईशान ऊर्ध्वलोकस्थितिप्रदः। कलीप्सितार्थवरदः कलिकल्मषनाशनः। कलितापहृदुन्मेषो निर्दोषक्लेशनाशनः। सर्वलोकसदावन्द्यः कर्पूरधवलोज्ज्वलः। कल्याणगुणसम्पूर्णः कनकाम्बरधारणः। कलङ्करहितः कालातीतः कारुण्यमूर्तिमान्। कार्यकारणदेहस्थः करुणापूर्णमानसः। कालदर्पदमी भव्यः कारणं कालभैरवः। औषधाकार ओङ्कार कर्मयोगविशारदः। कुमाराग्र्योतिचतुरः कृष्णः कुवलयेक्षणः। सर्वदेवातीतरूपः कोटिसूर्यसमप्रभः। कोलाहलप्रियो भानुः खलतापहरोजितः। कोमलाङ्गकृपासिन्धुः काषायाम्बरधारणः। कैलासनाथः कूटस्थः केशवः खलनिग्रहः। अव्यक्तरूपः कल्पान्तः एकस्थायी कृपानिधिः। गणनीयगुण एकान्तः गद्यपद्यप्रियो यशः। गणनीयसुचारित्रो गायत्रीमन्त्रबोधकः। गानप्रियो गुणनिधिः गीर्वाणपरिसेवितः। गीतोपदेशको गीतोर्धारकः सुगुणाकरः। गुणार्णवो गुणश्रेष्ठो गुणात्मा गुणवर्धनः। गोदावरीतीरवासी घनगम्भीरघोषणः। चतुर्वेदशिरोरत्नं चतुष्षष्टिकलानिधिः। चतुर्वेदसुसम्पन्नश्चैत्रश्चाञ्चल्यनाशनः। चन्द्रार्ककोटिसदृशश्चैतन्यं चन्द्रशेखरः। चारुरूपश्चारुशीलः कर्मठः कविपुङ्गवः। चित्स्वरूपश्चिदाभासश्चित्तवृत्तिः पवित्रकृत्। अन्तर्यामी चिदानन्दश्चिद्रूपश्चिन्मयः शिवः। जगद्गुरुर्जगत्पूज्यश्चरितामृतसागरः। जगत्प्रियो जगद्रक्षी छिन्नभक्तौघपातकः। जगत्साक्षी जगत्सेव्यो जगच्छ्रेष्ठो जगत्पतिः। जगद्विभागः कुशलो जगदीशो जगन्मयः। जगदुद्धारको गुह्यो जगदानन्दकारकः। जयप्रदो जगन्नाथो जगन्मायो जनप्रियः। जनाश्रयश्चन्द्रकलो जनजाड्यापहारकः। जनार्दनो जितक्लेशो जरामरणवर्जितः। जपाकुसुमसङ्काशो जन्मवैभवकारणम्। ज्योतिर्मयो ज्योतिरूपो जीवाधारो जितेन्द्रियः। ज्योतिःप्रकाशो गोविन्दस्तर्कशास्त्रार्थपण्डितः। जोड्यादिपल्लि सोमपस्तपो रूपस्तपोनिधिः। तपोमयः सत्पुरुषस्तपः फलप्रदायकः। तापत्रयविनिर्मुक्तस्त्रिमूर्तिस्त्रिगुणात्मकः। तापसहृद्गतस्तीव्रस्त्रिलोकात्मा त्रिविक्रमः। त्रिकालज्ञानसम्पन्नस्तेजो मूर्तिस्त्रयीमयः। अनिरुद्धगतिस्तीर्थ उपदेष्टादयामयः। तेजोमयस्त्रिलोकेशस्त्यागराजो दयानिधिः। त्रैगुण्यरूपो गोपालस्तृप्तो दर्पणशोभितः। दत्तात्रेयो दर्शनीयो दानशीलो दिगम्बरः। दाक्षिण्यमूर्तिः परमो दीनसन्तापनाशनः। दानशूरो दिव्यरूपो दुर्लभो दीनपालकः। दामोदरो दुराधर्षो दानधर्मपरोवरः। दानप्रियो दुराराध्यो दिव्यज्ञानो दिवः पतिः। दीनबन्धुर्दीनपोषी गुणज्ञो दीनवत्सलः। दीर्घव्रतो दीर्घदृष्टिरच्युतोऽचिन्त्यशक्तिमान्। तत्परो दुःखशमनः सर्वाभीष्टप्रदायकः। दुःस्वप्ननाशनो दुष्टजनोद्धारी दृढव्रतः। समस्तदेव विनुतो देवदेवः परात्परः। श्रीदेवगिरिसत्पुत्रो दैवज्ञो दैत्यदारणः। द्वारकामायि संवासी सर्वदोषनिवारणः। धनधान्यप्रदो दिव्यो धनमाङ्गल्यदायकः। धनाध्यक्षो धर्मचारी धन्यो धर्मपरायणः। धर्मसंस्थापनो दीप्तस्तीक्ष्णो धर्मतत्परः। धर्मशास्त्रार्थविज्ञानो धर्मिष्ठो धर्मपोषकः। धर्मस्थापननिष्ठावान् गोत्रक्षेत्रोधराधरः। धर्महेतुर्धर्मकर्ता नटो नाट्यमनोहरः। धुरन्धरो नारसिंहो दुर्निवारः कलानिधिः। नवनीतनटो नादबिन्दुर्नादस्वरूपकः। नादानन्दो नागशायी नानारूपो निरञ्जनः। शास्त्रवित्क्षेत्रसंवासी नानाशास्त्रार्थपण्डितः। नित्यशुद्धो नित्यपुष्टो निर्गुणो भक्तिबोधनः। नित्यानन्दो निराकारो नाम रक्षापरायणः। नित्यवैभवसंयुक्तो निरवद्यो निगमधृत्। नित्योत्सवो निरातङ्कः सुधाकरनिभाननः। निरपायो निर्मलात्मा नटेशो निरहङ्कृतिः। निरालम्बो निश्चलात्मा निर्विकारः सुनिश्चलः। निर्विकल्पो निष्कलङ्को निष्प्रपञ्चो निरीहकः। नृत्यलोलो नीलकण्ठः पवित्रो नित्यसुन्दरः। नीरजाक्षो घनश्यामो देहबाह्यविहारकः। पर्तिनाथः पद्मनाभः पद्माख्यपुरनायकः। पर्तिग्रामोद्भवः पर्तिक्षेत्रवासी परात्परः। पङ्कजाक्षः पशुपतिः परमात्मा पुरोगमः। परं ब्रह्म परं मित्रं पुण्यः पण्डितपण्डितः। परमार्थपरित्राता पावनः परमेश्वरः। नरनारायणो दाता परमैश्वर्यकारणम्। पापहृत्परमस्पष्टः परमानन्दमूर्तिमान्। पञ्चाक्षरः पापदूरः पराशक्तिपरिग्रहः। पाण्डुरङ्गः पूर्णबोध उपकारपरायणः। पुरुषोत्तम ईशेषः पीडाहारी पुरातनः। पुराणपुरुषः पुट्टपर्तिशापविमोचकः। पूर्णानन्दः पुलकभूषी पर्तिपुष्टिफलप्रदः। पूर्वजः पुण्डरीकाक्षः पुण्यश्रवणकीर्तनः। प्रत्यक्षमूर्तिप्रणवः पिङ्गळः पुण्यपूरुषः। प्रणतार्तिहरः पूज्यः पुण्यदः पुण्यवर्धनः। प्रणवानन्दप्रत्यक्षं पूर्णः पुण्यपरायणः। प्रधानपुरुषः शान्तमानसः परिपालकः। प्रणवाकारः प्रणवः प्राणेशो जलदायकः। प्रशान्तिरक्षकः प्राज्ञः प्रशान्तिनिलयालयः। प्रशान्तिनिलयस्रष्टा प्रपन्नार्तिहरप्रियः। प्रसादमूर्तिप्रलयकारकः प्रियदर्शनः। प्रसन्नरूपो मधुरवदनो मधुसूदनः। सर्वेष्टदचलस्थः प्राणदप्रीतिवर्धनः। प्रेमप्रदप्रेममूर्तिप्रेमसाय्यवतारवान्। बलप्रमथनो बीजं प्रेमात्मा बन्धमोचनः। बलिष्ठो बहुभाषाविद्ब्रह्म ब्रह्मविवर्धनः। विश्वव्याप्तो ब्रह्मरूपो ब्रह्मानन्दश्चिदम्बरः। ब्रह्मचारी व्यक्तवेदो बिन्दुवासी मनोहरः। ब्रह्मविष्ण्वीश्वराकारो ब्रह्मशक्तिधनुर्धरः। ब्रह्मोपदेशकृद्भक्तवत्सलो भक्तसुप्रियः। भगवान् भक्तमन्दारो भक्तलोलो महानिधिः। भक्तौघहृदयारामो सद्भक्तहृदयालयः। भावो भक्तपराधीनो भक्तदुःखनिवारकः। भक्तेष्टदेवतामूर्तिर्भक्तशक्तिप्रदायकः। भक्तौघरक्षानिपुणो भक्तिमुक्तिप्रदायकः। स्वयंभुर्मूलप्रकृतिर्भक्ताभीष्टप्रदायकः। भवतापहरो मन्त्रो भक्तानुग्रहमूर्तिमान्। भस्माविर्भावसद्धस्तो भक्तरक्षासुदीक्षितः। भक्तिज्ञानप्रदो भक्तिवर्धनो ज्ञानदीपकः। भवरोगहरो बन्धमोचनो भवनाशनः। भरद्वाजर्षिगोत्रोर्भूर्भस्मदो भवभञ्जनः। भूतावासो भ्रान्तिदूरः प्रकाशो भजनप्रियः। भूतभव्यभवद्वर्ज्यो भस्मोद्धूलितविग्रहः। भोज्यप्रदो मकाराख्यो महाभागवतप्रियः। भक्तिमुक्तिप्रदः स्वर्गापवर्गादिप्रदायकः। महनीयगुणात्मा सन्मतविद्वेषभञ्जनः। महादेवो महातेजा भास्करो भाग्यवर्धनः। महितात्मा महाशक्तिर्भ्राजिष्णुफलदायकः। महोदयो महोदारो मधुरो मदनाशकः। महेश्वरो मुक्तिदाता मन्दस्मितप्रभाकरः। मातापितृगुरुप्रख्यो मन्दहासमुखाम्बुजः। मन्त्रसारो मन्मथाख्यो मनोवाचामगोचरः। मन्त्रतन्त्रादिविद्याढ्यो मन्त्रतन्त्रविशारदः। मानवो मानसंरक्षी मनोरथप्रपूरकः। मात्सर्यनाशको मार्गबन्धुर्मायाविनाशकः। मायातीतो मोहनाशी माधवत्वप्रदायकः। मायाविमोचनो मान्यप्रग्रहो मुनिसेवितः। प्रशान्तो मारजनको मायाहीनो मुनिप्रियः। मूलाधारो व्यक्तरूपो मायामानुषरूपकः। मृत्युञ्जयो मोहनाङ्गो शिर्डीगतयशस्तनुः। माङ्गल्यदो मङ्गलदो यमशिक्षानिवारणः। यमुनातीरविहारोत्को यक्षकिन्नरसंस्तुतः। यज्ञेश्वरो यज्ञगोप्ता यज्ञसंरक्षणस्थिरः। योगेशवन्दितो योग्यो योगक्षेमपरायणः। योगक्षेमप्रदो योगनिधिर्योगीश्वरेश्वरः। रङ्गनाथस्तवो दाता रत्नाकरकुलोद्भवः। शुभलक्षणलक्षण्यो यशस्वी यज्ञपूरुषः। रूपलावण्यसम्पन्नो रजःसत्त्वगुणान्वितः। रामलिङ्गो रजोहीनो रागद्वेषविनाशकः। राजीवलोचनो रामो रामकृष्णशिवात्मकः। राजवंशजनी रुद्रो राघवो रोगनाशकः। रुद्राक्षानुग्रहो लोकनाथो लीलाप्रदर्शकः। लिङ्गोद्भवो लोकबन्धुरूपलावण्यविग्रहः। लोकवन्द्यो लोकपूज्यो लीलामानुषविग्रहः। लोकाध्यक्षो लोभनाशो लोकरक्षापरायणः। लोहिताक्षो वरगुणो लोकशोकविनाशकः। वसुप्रदो वागधीशो वरिष्ठो वंशवर्धनः। वाचस्पतिर्वासुदेवो विकल्पपरिवर्जितः। विचेतनो विघ्ननाशो वितीर्णामृतबिन्दुमान्। वरदो निगमस्तुत्यो वरेण्यो विघ्ननायकः। वरशीलो विश्वमूर्तिर्विधाता विघ्ननायकः। विद्यारम्भकरो वन्द्यो विद्यालङ्कारभूषितः। विद्याधरो विरूपाक्षो विद्वान् बुधजनप्रियः। विप्रप्रियो विशालः हृद्विशिष्टो विबुधाश्रयः। विशालाक्षो विशुद्धात्मा वेदात्मा वेदपूरुषः। विश्वमूर्तिर्विश्वकर्मा विश्वेशो विश्वरूपकः। व्याख्यातृदेवो विमलो वेदवेदान्तसारधृत्। श्रीवेङ्कटेश्वरो बृन्दावनचारी तदाख्यकः। वीणागानानुकृत्ताळो वेदविद्भिरुपाश्रितः। वामनो वृत्तसंस्कारो वेदविद्वत्सुपोषकः। वेदाधीशो वेदवेद्यो वेदगर्भो विकुण्ठपः। वेदशास्त्रेतिहासकृदुत्तमः शत्रुमर्दनः। वेदान्तविमलो विप्रः शरणागतवत्सलः। वेदाङ्गशक्तिधृग्विष्णुः शरण्यः शशिशेखरः। शक्तिप्रदशीलकीलो शत्रुशक्तिविनाशकः। शतमानप्रदः शान्तः शरणागतरक्षकः। शान्ताकारः शरवणो नित्यशान्तजनप्रियः। शान्तिदेवः शुभ्रवस्त्रः शाश्वतः शान्तिदायकः। शुद्धस्फटिकसद्रूपः शिवशक्तिस्वरूपकः। विनुतश्रुतिसम्पन्नः शुद्धमार्गप्रदायकः। श्रेयो विहरणश्रेष्ठः शुभदशिष्टपालकः। शुद्धसत्त्वस्थितः सूर्यमण्डलान्तर्गतः शुभः। शुद्धः शुद्धज्ञानमार्गदर्शकः श्रुतिसागरः। शेषशायी शोकनाशी षण्मुखः श्यामसुन्दरः। शिरिडी सायि पुनारूपी सायभिन्नावतारकः। क्षामरक्षी क्षामहर्ता शिर्डीपुरमहाप्रभुः। क्षमाधरो क्षमाकारो क्षयवृद्धिविनिर्गतः। सर्वसंशयसंच्छेत्ता सत्यक्षिप्रप्रसादकः। क्षेत्रपाली क्षेमदाता क्षेत्रज्ञक्षात्रनाशकः। सत्यनारायणस्कन्दः सकलागमपारगः। सत्यव्रतः सत्यसन्धः सर्वतत्त्वप्रबोधकः। सत्यज्ञानमयः सत्यप्रियः सत्यस्वरूपकः। सत्यानन्दः सत्यशिवः सत्यधर्मपरायणः। सत्यसङ्कल्पकः सत्यावासः सत्यप्रबोधकः। सत्स्वभावा सत्स्वरूपा सत्यवाक्सत्त्वचिन्तकः। सदाशिवः सदानन्दः सदा सद्भक्तचिन्तकः। सनकादिमुनिस्तुत्यो भक्तसन्देहकृन्तकः। सनातनः सन्निधानः कार्यकारणनिर्गतः। सन्मौनिशरणः सच्चिदात्मा समविभावनः। संन्यासी सच्चिदानन्दः सर्वात्मा सर्वहृत्प्रियः। सामरस्य गुणानन्दी सामरस्य परायणः। सन्मार्गस्थापनाचार्यः सर्वशक्तिस्वरूपकः। समस्तदोषग्रहणः सर्वान्तर्यामिरूपकः। सरसः सर्वसम्पूज्यः सर्वारिष्टनिवारकः। सर्वाधारः सर्वदेवमयः सर्वफलप्रदः। सर्वमङ्गलसन्धाता सर्वपापक्षयङ्करः। यशस्वी सर्वविख्यातः सर्वविघ्नविनाशकः। सर्वबाधाहरः सर्वदुःखनाशी सहायकः। सर्वसिद्धिप्रदः सर्वलक्षणाढ्यः सुरेश्वरः। नित्यसङ्गीतसन्तृप्तः सर्वज्ञः सङ्कटापहृत्। सन्निरन्तरसम्पूज्यः सम्पूर्णः सर्ववर्धकः। साधकानुग्रहार्धोक्तवटवृक्षशुभङ्करः। साधुमानससंशोभी साधुः साधनप्रेरकः। सारसाक्षः साधुरक्षी व्यापकः साधुवर्धनः। श्रीधरः सिद्धसङ्कल्पः शुभगः साधुपोषकः। सिद्धीश्वरः सिद्धिदाता साधुमानसशोधकः। सुकुमारः सुरवरः सिद्धिसङ्घसमन्वितः। सुदर्शनः सुन्दरास्यः सिद्धार्थः सुमनोहरः। शुभदः सुन्दराकारः सुखकृत्सुरनायकः। सुलोचनः सुप्रसादः सुप्रदीपः सुशीलकः। सृष्टिस्थितिलयः सूक्ष्मः सुब्रह्मण्यः सुवृत्तवान्। स्वेच्छोद्भूतसुधापात्रः सोमस्कन्दो हरिप्रियः। हरिरूपः सुसन्तृप्तः स्थूलसूक्ष्मप्रदर्शकः। हिरण्यगर्भो हृतकृत् हृदयग्रन्थिभेदकः। हृद्विहारो हृषीकेशो ज्ञानमूर्तिर्महानिधिः। ज्ञानस्वरूपकस्तोत्रं सद्गुरुज्ञानसिद्धितः। ज्ञानप्रकाशको हंसो ज्ञानमार्गप्रदर्शनः। ज्ञानावतारी सदृष्टिर्ज्ञानवैराग्यदायकः। ज्ञानगम्यो ज्ञानचक्षुर्ज्ञानविज्ञानशोभितः। ज्ञानेश्वरो ज्ञाननेत्रमणुर्नादपरात्परः। भगवान् सत्यसायीशो युगदेवः सुसम्मतः। सामगानप्रियोऽभीष्टवरदो देवकीसुतः। परोक्षप्रिय औदुम्बरो मायामानुषाकृतिः। सनातनमतोद्धर्ता मतविद्वेषभञ्जकः। तेजोमूर्तिरम्यरूपो हरिहरो लोकशासनः। विश्वरूप्युष्णशमनः सर्वमार्गसुसम्मतः। अरूपाव्यक्तकोऽभीष्टवरदोमितनाशनः। गम्भीरकीर्तनासक्तः सुधीजनसुपोषकः। सर्वविद्याधिपः पुण्यकृदेनौघविनाशकः। सर्वदेवातीतदेवः प्रणतार्तिविनाशकः। शान्तिस्तूपविनिर्माता वेदविद्वत्सभापतिः। मानवाभ्युदयाकाङ्क्षी सेवासमितिकारणम्। नारायणान्नसंधाता मनोरथविनिग्रहः। आपन्नार्तिप्रशमनो ग्रामसेवाप्रचारकः। विभिन्नतैकसद्रष्टा भक्तिसेवाप्रदायकः। यथोक्तकरणाचार्यो रोगपीडाहरो हरः। निःशुल्कविद्यादाता क्रमशिक्षणशिक्षकः। सत्यज्योतिकृतावासो जनशीलचिकित्सकः। इन्धनीकृतवाह्पूरः सर्वशिल्पविशारदः। वदन्मूकश्चलत्पङ्गुः पश्यन्नन्धकृताकृतः। स्वर्णबिल्वदलस्रष्टा वीटीरागारुणाधरः। वेदादिश्रवणासक्तः आत्मलिङ्गप्रदायकः। नादबिन्दुकलातीतो ज्योतिर्लिङ्गप्रदायकः। निराडम्बर आश्चर्यदेहः सर्वकलाप्रियः। बालयोगीश्वरो दिव्यहस्तः सर्वामयाहरः। नानार्धबोधको व्याजकरुणः पुण्यवीक्षणः। मनोवागिन्द्रियातीतः फालाक्षस्तुतनारदः। सायि गीता दत्तमालो सायि गीता नमस्कृतः। व्याघ्रचर्माधिष्ठितात्मा वियद्दत्तसुभेक्षणः। मृतजीवसमाहर्ता करवीरसुमप्रियः। मात्राज्ञापालनासक्तो जटामण्डलमण्डितः। सर्वदेवातीतरूपः सर्वमन्त्रस्वरूपकः। सायि नाम सहस्राख्यं स्तोत्रं सायि पदार्पितं। निर्मितं भक्तिभावेन श्रीसुब्रह्मण्यशर्मणा। एतत्फलं सर्वदेवतातीतस्वरूप भगवत् श्रीसत्यसाई रामार्पितमस्तु। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।